श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वादशोऽध्यायः मैत्रेय उवाच इति ते वर्णितक्षत्त कालाख्यपरमात्मनः महिमा वेदगर्भोऽथ यथा स्राक्षीन्निबोध मे ससर्जाग्रेन्धतामिश्रमततामिश्रमादिकृत् महामोहञ्च मोहञ्च तमस्याज्ञानवृत्तयः दृष्ट्वा पापीयसीं सृष्टिम् नात्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसान्यां ततोऽसृजत् सनकं च सनन्दं च सनातनमथात्मभूः सनत्कुमारं च मुनि निष्क्रियान्नूर्ध्वरेतसः तान् बभाषे स्वभूः पुत्रान् प्रजासृजत पुत्रकाः तन्नैच्छन्मोक्षधर्माणो वासुदेव परायणाः सोऽवध्यातसुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे धिया निगृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः स वैरुरोददेवानां पूर्वजो भगवान् भवः नामानि कुरुत मे धातः स्थानानि च जगद्गुरो इति तस्य वचः पाद्मो भगवान् परिपालयन् अभ्यधात् भद्रया वाचा मारोदिस्तत्करोमि ते यदरोदिसुरश्रेष्ठ सोद्वेग इव बालकः ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः हृदिन्द्रियाण्यसुर्व्योम वायुरग्निर्जलं महि सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे मन्युर्मनुर्महिनसो महान् शिवरुतध्वजः उग्ररेता भवः कालो वामदेवो धृतव्रतः धीर्वृत्तिरुशनोमा च नियुत्सर्पिरिलाम्बिका इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः गृहाणैतानि नामानि स्थानानि च स योषणः एभिःसृजः प्रजा बह्वीः प्रजानामस्मि यत्पतिः इत्यादिष्टः स गुरुणा भगवान् नीललोहितः सत्त्वाकृतिस्वभावेन ससर्जात्मसमाः प्रजाः रुद्राणां रुद्रसृष्टानां समन्ताग्रसतां जगत् निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कत अलं प्रजाभिः सृष्टाभिरीदृशीभिः सुरोत्तम मया सदहन्तीभिर्दिशश्चक्षुर्भिरुलुबणैः तप आतिष्ठ भद्रन्ते सर्वभूतसुखावहम् तपस्यैव यथा पूर्वम् सृष्टा विश्वमिदम् भवान्
तपसैव परं ज्योतिर्भगवन्तमधोक्षजम् सर्वभूतगुहावासोमञ्जसा विन्दते पुमान्। मैत्रेय्य उवाच, एवमात्मभुवादिष्टो परित्रम्य गिरां पतिम् बाढमित्यमुमामन्त्र्यो विवेश तपसेवनम्। अथाभिध्यायतः सर्गम् दशपुत्राः प्रजज्ञिरे भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः। मरीचिरत्र्यङ्गिरसौ पुलस्त्य पुलः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः। उत्सङ्गान्नारदो जज्ञे दक्षोऽङ्गुष्ठात् स्वयम्भुवः। प्राणाद्वसिष्ठः सञ्जातो भृगुस्त्वचिकरात् क्रतुः। पुलहो नाभितो जज्ञे पुलस्त्यः कर्णयो ऋषिः। अङ्गिरामुखतोक्ष्णोत्रिर्मरीचिर्मनसोऽभवत्। धर्मस्तनाद्दक्षिणतो यत्र नारायणः स्वयम्। अधर्मपृष्ठतो यस्मान्मृत्युर्लोकभयङ्करः। हृदि कामो भ्रुवः क्रोधो लोभश्चाधरदच्छदात्। आस्याद्वाक्सिन्धवो मेढ्रान्निरुति पायोरघाश्रयः। छायाया कर्दमो जज्ञे देवहूत्याः पतिः प्रभुः। मनसो देहतश्चेदम् जज्ञे विश्वकृतो जगत्। वाचम् दुहितरम् तन्वीम् स्वयम्भुर्हरतिम् मनः। अकामाम् च कमे क्षत्त सकाम इति न श्रुतम्। तमधर्मे कृतमतिम् विलोक्य पितरम् सुताः। मरीचिमुख्या मुनयो विश्रम्भात् प्रत्यबोधयन्। नैतत्पूर्वैः कृतम् त्वद्येन करिष्यन्ति चापरे। यत्त्वम् दुहितरम् गच्छेरनिगृह्णाङ्गजम् प्रभुः। तेजीयसामपि ह्येतन्न सुश्लोक्यम् जगद्गुरो। यदवृत्तमनुतिष्ठन्न वै लोकक्षेमाय कल्पते। तस्मै नमो भगवते य इदं स्वेन रोचिषा। आत्मस्थं व्यञ्जयामास सधर्मं पातुमर्हति। स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन्। प्रजापतिपतिस्तन्वं तत्याज्य व्रीडितस्तदा। तां दिशो जगृहुर्घोराम् निहारं यद्विदुस्तमः। कदाचिध्यायतः स्रष्टुर्वेदा आसंश्चतुर्मुखात्। कथं श्रक्ष्याम्यहं लोकान् समवेतान् यथा पुराम्। चातुर्होत्रं कर्मतन्त्रमुपवेदनयैः सह। धर्मस्य पादाश्चत्वारस्तथैवाश्रम वृत्तयः। विदुर उवाच, स वै विश्वसृजामीशो वेदादीन्मुखतो सृजत्। यद्यदयेना सृजद्देवस्तन्मे
ब्रूहितपोधनम्। मैत्रेय उवाच ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शस्त्रमिज्यां स्तुतिर्स्तोमम् प्रायश्चित्तम् व्यधात् क्रमात्। आयुर्वेदम् धनुर्वेदम् गान्धर्वम् वेदमात्मनः स्थापत्यम् चासृजद् वेदम् कर्मात् पूर्वादिभिर्मुखैः। इतिहासपुराणानि पञ्चमम् वेदमीश्वरः सर्वेभ्यः एव वक्त्रेभ्य ससृजे सर्वदर्शनः। षोडशोक्तौ पूर्ववक्त्रात् पुरीष्वग्निष्टुतावथ आप्तोर्यामातिरात्रौ च वाजपेयं स गोसवम्। विद्यादानं तपः सत्यं धर्मस्येति पदानि च आश्रमांश यथा संख्य मनुसृजत् सह वृत्तिभिः। सावित्रं प्राजापत्यं च ब्राह्म्यं चाथ बृहत् तथा वार्ता सञ्जयशालीन शीलोञ्च इति वै गृहै। वैखानसावालखिल्यौ दुम्बरा फेनपावने न्यासे कुटीचकः पूर्वम् बह्वोदोहंस निष्क्रियौ। आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृतयश्चासन् प्रणवो ह्यस्य दह्वतः। तस्योष्णिगासीलोमभ्यो गायत्री च त्वचो विभोः तृष्टुमौ सा स्मृतोऽनुष्टुब्जगत्यस्थ प्रजापतेः। मज्जाया पङ्क्तिरुत्पन्ना बृहती प्राणतो भवत् स्पर्शस्तस्याभवज्जीव स्वरो देह उदाहृतः। ऊष्माणमिन्द्रियाण्याहुरन्तस्था बलमात्मनः स्वरासप्तविहारेण भवन्ति स्म प्रजापतेः। शब्दब्रह्मात्मनस्तस्य व्यक्तात् व्यक्तात्मनः परः ब्रह्मावभाति वितो नाना शक्त्युपबृंहितः। ततोपरामुपादाय ससर्गाय मनो दधे ऋषीणां भूरि वीर्याणामपि सर्गमविस्तृतम्। ज्ञात्वा तद्हृदये भूयश्चिन्तयामास कौरव न हेधन्ते प्रजानूनम् दैवमत्र विघातकम्। अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदा एवं युक्तकृतस्तस्य दैवं चावेक्षतस्तदा। कस्य रूपमभूद्वेधा यत्कायमभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत। यस्तु तत्र पुमान्सोऽभून्मनुस्वायम्भुवस्वराट् स्त्रियासीत् शतरूपाख्या महिष्यस्य महात्मनः। तदा मिथुनधर्मेण प्रजाह्यधाम्बभूविरे स चापि शतरूपायां पञ्चपत्यान्यजीजनत्।
प्रियव्रतोत्तानपादौतिस्रः कन्याश्च भारत आकुतिर्देवहूतिश्च प्रसूतिरिति सत्तम आकूतिं रुचये प्रादात् कर्दमायतु मध्यमाम् दक्षायादात् प्रसूतिं च यत् आपूरितं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः